मन्मनाभवमद्भक्तो भव मद्भक्तो मद्याजी मां नमस्कुरु मामेवैष्यसि युक्तैवम् आत्मानम् मत्परायणः इति श्रीमद्भगवद्गीतायाम् श्रीकृष्णार्जुन राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः मत् मनः भव मत् भक्तः मत् याजी मां नमस्कुरु मां एव एष्यसि युक्त्वा एवम् आत्मानम् मत्परायणः मन्मना भव मद्भक्तो मन्मना भव मद्भक्तो मद्याजीमान् नमस्कुरो मद्याजीमान् नमस्कुरो मा मेपैष्यसि युक्त्वैवम् मे वैष्यसि युक्त्वैवम् आत्मानं मत्परायणः आत्मानं मत्परायणः मन्मना भव मद्भक्तो मद्याजीमान् नमस्कुरु मन्मना भव मद्भक्तो मद्याजीमान् नमस्कुरु मा मे वैष्यसि युक्त्वैवमात्मानं मत्परायणः मा मे वैश्यसि युक्त्वैवमात्मानं मत्परायणः मन्मनाभव मद्भक्तो पद्याचीमात्मस्कुरु मामे वैष्यसि युक्त्वैव मात्मानं मत्परायणः मन्मना भव मद्भक्तो मद्याजीमान् नमस्कुरु मामे मे वैश्यसि युक्त्वैव मात्मानं मत्परायणः ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु दिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाम् ब्रह्मविद्यायाम् योगशास्त्रे योगशास्त्रे श्रीकृष्णार्जुन श्रीकृष्णार्जुनसंवादे राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः राजविद्या राजगुह्ययोगो नाम नवमोऽध्यायः हरिः ॐ तत्सत् हरिः ॐ तत्सत्